अभिवादये अहमस्मि रेखा अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी वार्षिक भारत आसियान सम्मेलने पूर्वी एशिया सम्मेलने च भागग्रहणार्थं द्विदिवसीय लाओस यात्रायै अद्य प्रस्थास्यति। आसियान भारत शिखर सम्मेलनं भारतस्य एक्ट ईस्ट नीतेः संवर्धन दिशि महत्वपूर्णां भूमिकां निर्वक्ष्यति। चतुर्दशे आसियान भारत शिखर सम्मेलने आसियान क्षेत्रे व्यापार संवर्धनं मुख्य कार्यसूच्यां सम्मिलितम् अस्ति। जम्मू कश्मीरे शांति प्रवर्तनार्थं द्विदिवसीय यात्रां संपाद्य प्रतिनिवृत्तं सर्वदलीयं प्रतिनिधिमण्डलं अद्य नवदिल्ल्यां उपवेशनम् अनुष्ठास्यति। उपवेशनेस्मिन् प्रतिनिधिमण्डलस्य सदस्याः अस्याः यात्रायाः निसृत परिणाम विषये परिचर्चयिष्यन्ते। इतः प्राक् सर्वदलीय प्रतिनिधिमण्डलस्य प्रतिनिवृत्तेः अनन्तरं गृहमन्त्री राजनाथसिंहः भावि रणनीति विषये प्रधानमन्त्रिणा सह परिचर्चितवान्। यद्यपि प्रशासनेन पूर्वमेव स्पष्टीकृतं यत् कश्मीरोपत्यकायां शान्ति सन्धारणार्थं संविधानस्य मर्यादायाः अन्तर्गतमेव पदक्षेपो विधास्यते। सर्वोच्च न्यायालयीय निर्देशम् अनुसृत्य तमिलनाडु राज्याय कावेरी नद्याः जल विमोचनस्य अनन्तरं कर्णाटके आन्दोलनं तीव्रीभूतम् अस्ति। राज्यस्य कृषकाणां कन्नड समर्थकानां च संघटनैः गतदिने बेंगलुरु मैसूर राजमार्गः पिहितः। सर्वोच्च न्यायालयेन कर्णाटकं निर्दिष्टं यत् तत् तमिलनाडु राज्यस्य कृषकाणां समस्याः समाधातुं आगामि 10 दिवसेषु तमिलनाडु राज्याय 15,000 क्यूसेक् मितं जलं विमोचयतु। अस्य निर्देशस्य अनन्तरं विवादोऽयं गभीरः सञ्जातोऽस्ति। अद्य प्रभृति प्रारभमाणासु पैरालिम्पिक क्रीडा स्पर्धासु भूयोऽपि 4,000 क्रीडकाः भागं गृहीष्यन्ति। एताः स्पर्धाः अद्य प्रभृति 18 दिनाङ्कपर्यन्तं रियोनगरे समायोजयिष्यन्ते। विगतशताब्देः षष्टितमे वर्षे पैरालिम्पिक स्पर्धाः रोमनगरे प्रारब्धाः। भारतेन पैरालिम्पिक स्पर्धासु अधुनावधि आहत्य 8 पदकानि अधिगतानि सन्ति, येषु 2 सुवर्णपदके स्तः। सम्प्रति द्रुतवार्ताः। कश्मीर विषये उलेमा इति मुस्लिम धर्मगुरूणां प्रतिनिधिमण्डलमेकं गतदिने गृहमन्त्रिणं राजनाथसिंहम् अमिलत्। उपवेशनानन्तरं प्रतिनिधिमण्डलेन प्रोक्तं यत् कश्मीरसमस्यायाः समाधानं भविष्यति इति विश्वस्यते। प्रधानमन्त्री कृषिसेचनयोजनां तीव्रीकर्तुं जलसंसाधनमन्त्रालयेन नाबार्ड बैंकेन च सहमतिपत्रमेकं हस्ताक्षरितम्। अस्यान्तर्गतं 670 कोटिरूप्यकाणि व्ययीकरिष्यन्ते। आम आदमी पार्टी इति दले विवादम् अभिलक्ष्य समाजसेवी अन्ना हजारे वर्येण चिन्ता प्रकटिता, तेनोदीरितं यत् असौ खिन्नोऽस्ति। राष्ट्रपति प्रणब मुखर्जी गतदिने नवदिल्ल्यां भारतीय सूचना लेखा वित्त व्यापार सेवानां 75,000 वर्षीयान् प्रशिक्षणाधीनाधिकारिणः अमिलत्। अधिकारिणः सम्बोधयता तेनोदीरितं यत् लोकसेवकत्वेन समक्षं समागतानां समाह्वानानां सम्मुखीकरणं तैः गभीरतया उत्कृष्टतया च करणीयम्। ब्रिक्स चलचित्र महोत्सव गतदिने नवदिल्ल्यां सम्पन्न। केन्द्रीय सूचना प्रसारण मंत्री एम वेंकैया नायडू चलचित्र महोत्सव संबोधितवान्। प्रीति राठी अम्ल क्षेपण प्रकरणे गतदिने मुंबईयाः सत्र न्यायालयेन आरोपी अंकुर पनवरः दोषी प्रमाणितः। न्यायालयेन अद्य दण्डः श्रावयिष्यते। अखिलेऽपि देशे विनिर्माणेषु समवायेषु च कार्यनिरतेभ्यः कर्मकरेभ्यः कर्मकर राज्यागोपनिगमस्य चिकित्सालयेषु आधुनिक चिकित्सीय सौविध्यं प्रापयिष्यते। केन्द्रीय श्रम वृत्तिता मन्त्रिणा बण्डारु दत्तात्रेयेण गतदिने नवदिल्ल्यां दृश्य श्रव्य दूरसंवाद माध्यमेन अस्योद्घाटनं विहितम्। विगत सप्ताहे दिल्ल्यां डेंगू रोगस्य 84,200 प्रकरणानि समक्षमागतानि। अपरतः अखिलेऽपि देशे प्रायः 28,000 डेंगू रोगिणः विज्ञाताः, अधुनावनि 60 रोगिणश्च मृताः। इराकस्य राजधान्यां बगदाद नगर्यां दुरापादितेन आत्मघात्याक्रमणेन 12 जनाः मृताः। अस्य विस्फोटस्य उत्तरदायित्वम् इस्लामिक स्टेट संघटनेन अङ्गीकृतम्। केन्द्रीय स्वास्थ्य मंत्री जेपी नड्डा अद्य कोलंबो नगरे 69वें योग सत्रस्य शुभारंभं विधास्यति। स्वास्थ्यं प्रति योगं प्रति च जागरूकतोत्पादनं भारत श्रीलंकयोः अस्य संयुक्त कार्यक्रमस्य उद्देश्यमस्ति। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मंगलम्।